श्री नमः द पर्सन बोर्न आउट ऑफ का उत्तरम एंड उत्तराडम स्टार चैंट दिस मंत्र टैम्स एवरीडे बिगेट एवरी थी इन हिस्स लाइफ ओम निवेशयन् सजस वर्तम्ज हिरण्ययेन स पिधारधेना देवो याधिभुवो न व्युपश्यन् अग्निं धूतं वृणीमहेहोदारं विश्ववेदसं अस्य यज्ञस्य सुक्रदुम् एषामीशे पशुपतिः पशूनां चतुष्पदमिषजद्युपदा निष्क्रीधोऽयं भागमेदुरायत्वोषा यजमानस्य सन्धु ॐ अधिदेवता अग्निः प्रत्यदिदेवता भगवदे आदित्याय नमः श्रीगुरुभ्यो नमः पर्सन् बोर्णौट् आफ् मृगशीर्षम् मगीर चित्र और ओर श्रविष्ठ स्टार टू बी चैंड दिस मंत्र फॉर सेवेन टाइम्स बी गेट एवरीथिंग इन दाइफिवृतिव्य अय अभागं रेधागं सिजिन्वती जिन्वती स्यो न प्रतिविभवनुक्षरनिवेशनीः यच्च नः शर्म सप्रदाः क्षेत्रस्य पति नावयगं हि जयामसि घामश्वं पोषयित् आस

एव्री डे दिसक्रमंत्रु बिगेट एव्रीथिंग इन हिस्स लाइफ इफ पॉसिबैंड ट्वेंटी टाइम एव्रीडेल बिकम वेरी ऋच भानवे हव्यम सुबोधम यो देव्यानि मानुषा जनो गिशन्दर्विश्वानि भित्मना जुहाति इन्द्राणी वासुनारिषु सुपत्नीमहमश्रमम् न्यह्यस्य अभरञ्झनजरसामरते पतिः इन्द्रं वो विश्वदस्परिर्हवामहे जनेभ्यः अस्माघमस्तु केवलः ॐ अतिदेवता इन्द्राणि प्रत्यदिदेवता इन्द्रसहित भगवते शुक्राय नमः गुरुभ्यो नमः द पर्सन बोर्न औट् ऑफ द स्टार्स रोहिणी हस्त अक्तम ऋण द श्रवण हास्टू दिस् मंत्र टेन टैम्स एवरीडे बिगेट एव्रिथिंग इन हिस्स लाइफ मे दुतेमृष अवावाजस्य संहते अप्सु मे सोमो अब्रवीधन्धर्विश्वानि वेषझम् अग्निं च विश्वशम्भुवमापश्च विश्ववेषती गौरिमिमायतलिलानि दक्षत्येगपदेुपति स चतुष्पती अष्टपधेर्नवपतेर्बभूषिसहस्र अक्षरपरमे व्यो ओम ॐ अधिदेवत अप् प्रत्यदिदेवत गौरीसहित भगवधे सोमाय नमः श्रीगुरुभ्यो नमः द पर्सन् बोर्न् औट् आफ़् Ayyulam, Triketa, Shrestha and Revadi star has to chant this Buddha mantra 17 times every day if not possible at least 10 times every day without fight to beget everything in their lives. मुद्बुद्ध्यस्वाग्ने प्रजिदा गृह्येण मिष्टा पूर्ते सगुंसृजेदा वयं च पुनः कृन्वगृष्ट्वापिदरं युवानमन्वादागुंसी त्वयिधन्धुमेधा इदं विष्णुर्विचक्रमे त्रेदानि तते पदम् समूढवस्य भागुं सुहे विष्णोरराडम श्री विष्णो आत्पृष्टम श्रीविष्णोश्च्रे एष्टोर्विष्णो शिरसि विष्णो आर्ध्रुवमशि वैष्णवम श्रीविष्णवे अतिदेवद विष्णु नारायण सहित भगवदुद नमः ओम श्री नमः द पर्सन बोर्न आउट ऑफ पुनर्वसु पुनर्धम और पुनःपूश विशाघम एंड ಪೂರ್ವ ಪ್ರೋಷ್ಠಪದ ಫೋರ್ ಪೂರ್ವತ್ತಾದಿ ನಕ್ಷತ್ರ ಹ್ಯಾಸ್ ಟು ಚಾಂಡ್ ದಿಸ್ ಪಂದ್ರ ಸಿಕ್ಸ್ಟೀನ್ ಟೈಮ್ಸ್ ಎವ್ರಿ ಡೇ ಇಫ್ ನಾಟ್ ಪಾಸಿಬಲ್ ಚಾಂಡ್ ಎಯ್ಟ್ ಡೇಟ್ಸ್ ಎವ್ರಿ ಡೇ ವಿಥೌಟ್ ಫೈಲ್ ಫಾರ್ ಬಿಟ್ಟಿಂಗ್ ಆಲ್ ದಸ್ಪೆರಿಟಿ ಇನ್ ಹೀಸ್ ಲೈಫ್ ॐ बृहस्पते अद्यधैर्यो अर्ह आद्युमद्युमाधिक्रतुमञ्जरेषु यद्धीत यस्यवसर्त प्रसाद तदस्मात् शुद्ध्रपिनं देहि धित्रम् इन्द्रमरुत्व पाहि सोमं ते अपि वस्तुतस्य तव प्रणेधे तव यज्ञाः ब्रह्मजज्ञानं प्रथमं बुरस्ताद्विश्रीमतः सुरुजो वेन आवहा स बुद्धिया उममा अस्य भिष्टा सदस्त्ययोनिमसदस्त्यविवहा ॐ अतिदेवद इन्द्रमरुधे प्रत्यधिदेवता ब्रह्मा सहित శ్రీ బృహస్పత శ్రీ గురుభ్యో నమ ద పర్సన్ బోర్న్ ఔట్ ఆఫ్ పుష్యం పూషం ఓర్ పూయ అని అనుషం ఓర్ అనురాధ అండ్ ఉత్ర టాధి ఉత్ర ప్రోష్టపద హేస్ టుస్ మంత్రం ఫార్ నైన్టీన్ టైమ్స్ एवरीडे इफ् नॉट पॉसिब प्लीज चैंट टेन टैम्स एवरीडे बिगेट आल द गुड लिस्वी रभीष्ट आबो बंधु संय्यो रिश्रबंधुन प्रजावधेन तदेधानन्यो विश्वजातानि परिता बभूव यत्कामास्तेजुहोमस्तन्नो अस्तु वयं गस्यामपतयोरयीणा इमयमप्रस्तरमाहि सीदाङ्गिरोभि पितृभिः संविधानः आगविशस्ता मंद्र आगविशस्तावनाराजन हिषा मतय स्वा ओं आदिदेवता प्रजापति प्रत्यदिदेवता धर्मराज सहित श्री गुरुभ्यो नम the person born with the birth star of ardhra theravadra swadhi Chodhi, and satabhishak Sadayam, achatram has to chant 18 times this mantra every day without fail at least 9 times to beget all prosperity in their entire life plan कया नश्चित्र आवुबधूते सथा मृतः सका कया च दुष्टया व्रध आयङ्गो कृष्णीरक्रमेण सधम् माधरं पुनः पितरञ्जप्रयं सुवः यत्ते देवी नुरुराभवन् दधा मद्धिवा सविसघम् इदंते ते तुश्याम आयुषो न मध्या तदा जीवित प्रमुख ओं अतिदेवता सर्पराज प्रत्यतिदे निर्दिसहित्रीराघवे सहित श्री गुरुभ्यो नमः पर्सन बोन् अश्विनी अश्वरी मघा मघम एंड मूला मूलम टर हैज टू चैंड दिस मंत्र सेवन टाइम्स एवरी डे टू बिगेट ऑल गुड फॉर्च्यून इन दर ओम केधुम कृण्वन्न केतवे पेशो मर्य अपेशसे समुषड्भिरजायत ब्रह्मादेवानाम् पदवी कवीनां ऋषर्विप्राणामहिषो मृगाणां सेनो ग्राणागस्वधिर्वनाग सोमः पवित्रमत्तिधिरेभन्ये स चित्रचित्रं चिदयन्तमस्मै जी चित्रचत्रं चन्द्रं रविम्बुरुहीदं बृहन्दं चन्द्रचन्द्राभिर्घृणतेजुषस्वा ॐ अतिदेवदब्रह्म भगवद्भ्यः केदुभ्यो नमः आदित्यादिनवग्रहदेवताभ्यो नमो नमः